सिन्दूरवर्णं द्विभुजं गणेशं लम्भोदरं पद्मदले निविष्टं ब्रह्मादिदेवै परिसेव्यमानं सिद्धिर्युतं तं प्रणमामि देवम् सृष्ट्यादौ ब्रह्मणा सम्यत् पूजितः फलसिद्धये पार्वती पुत्रः ऋणनाशं करोतु त्रिपुरस्य वदात् पूर्वं शिम्बुना सम्यगच्छितः सथैव पुत्रः हिरण्यकश्यपादीनं वदात् ते विष्णुनर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वदे देव्या गणनातः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वनात् पूर्वं कुमारेण प्रपूजितः सदैव पुत्रहा ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य विशुद्धये सदैव पुत्रहा। ऋणनाशं करोतु मे शिशिना कान्तिरुच्यर्थं पूजितो गणनायकः पार्वती पार्वतीपुत्रः पालनाय तापसं विश्वामित्रेण पूजितः सदैव पुत्रः ऋणनाशं करोतु मे इदं तृणाहरं सोत्रम् दिव्यधारिद्र्यनाशनम् एकवारं पटेर्नित्यम् वर्षमेकं समाहितः धारित्यदारुणं त्वक्त्वा कुबेरसमतामृजे